गौतमः अहम् अद्य भवतां समक्षे संस्कृतभाषायाः महत्त्वम् इति विषये किञ्चित् वदामि अतः भवन्तः ध्यानेन श्रोष्यन्ति इति ऋषीणां ध्यानं गहनमननावाप्तसूयसः श्रुतीनां शास्त्राणां निखिल ऐसा ही सुर भारती कथ्यते अस्य व्याकरणं पाणिनि निर्मितानि सूत्राणि च जगतः सर्वातिशयं आश्चर्यम् पूर्वं केवलं संस्कृतं इति जिज्ञासितं चेत् परिष्कृतं परिशुद्धं व्याकरणादि दोषरहितं यत् तत् संस्कृतं प्राचीनैः ऋषिभिर्मुनिभिश्च भाषागत दोष परिष्कारेण अपशब्दादि दोषवारणेन या परिष्कृता भाषा व्यवहृता मानिता सैव संस्कृत भाषा नामना संबोध्यते प्रशस्यते आद्रियते च अस्याम भाषायामेव व्यास भाषकालीन दास भवभूति प्रभृतीनां कवि पुंगवाणां वाणी संरक्षिता वर्तते सम उपसर्ग पूर्वक क्रिय धातोः कत प्रत्यये सति सूडागमे संस्कृत इति शब्दः निष्पन्नो भवति अथ उक्तं च विद्वांसो हि देवाः विद्वज्जन व्यवहारिता चेयं भाषा सैव देवभाषा वेदवाणी गिर्वाणवाणी गिर्वाण गिर्त्यादिभिर्नामध्येयै व्यवह्रियते इयमेव भाषा विकृति मापन्ना प्राकृतभाषा पदोपगतवति सेयं भाषा भारतीयानां प्राणरूपिणी जीवनो नायिका सत्पथ प्रदर्शनी आचार विचार प्रवृत्तिनी कर्तव्य कर्तव्य बोधनी लोकद्वैहित संपादनी च संस्कृतस्य विपुलं साहित्यम् संस्कृत भाषा अतीव वैज्ञानिकी विद्यते भारतवर्षस्य समस्तमपि प्राचीनं वाङ्मयं संस्कृत भाषा मात्रे वामतिष्ठते अस्यामेव भाषायामेव उपनिबद्धाः वैदिक वाङ्मयं रामायणं महाभारतं पुराणानि काव्यानि नाटकानि नीतिग्रन्थाद्रयश्चोपलभ्यन्ते न केवलम् एतदेव अपि तु व्याकरणं ज्योतिषं गणितं अर्थशास्त्रं राजनीतिशास्त्रं छन्दशास्त्रं कोशग्रन्थाश्च अस्याम भाषायां गौरवमपि वर्धयन्ते संस्कृतस्य महत्त्वं गौरवं च संस्कृतभाषायाः महत्त्वं न केवलं भारतीयैव अपि तु पश्चात्तैरपि सर्वदा अङ्गीक्रियते विश्वस्य प्राचीनतमं साहित्यम् अत्रैव उपलभ्यते संस्कृतभाषा सर्वासाम् आधुनिकानां भाषाणां जननी अस्ति सन्ति लोके बहवः भाषाः येषु संस्कृतभाषा प्राचीना समृद्धा च तदा आरभ्य अद्य यावत् याः याः शिक्षाः सन्ति यानि यानि ज्ञानविज्ञानि सन्ति ताः ताः शिक्षाः तानि तानि ज्ञानविज्ञानि अस्याम् भाषायां सन्निहितानि सन्ति अतः उक्तं च एतत् देशप्रसूतस्य सकाशादकजन्मनः स्वं स्वं चरित्रं शिक्षेयं पृथिव्यां सर्वमानवाः अनेकदृष्ट्या अस्याः भाषायाः महती उपयोगिता विद्यते अस्माकं सम्पूर्णं संस्कृतं साहित्यं यम् उपदेशं ददाति तेन न केवलं भारतीयानां कृते अपि तु सम्पूर्णमानवतायाश्च हितं भवितुम् अर्हति संस्कृतभाषा इव भारतस्य प्राणभूता भाषा अस्ति एषैव समस्तं भारतवर्षमेकसूत्रे बध्नाति अतः भारतीयगौरवस्य रक्षणाय एतस्याः प्रसारश्च सर्वैरेव कर्तव्यः इति धन्यवादः